ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अज पञ्चविंशतितमोऽध्यायः। मैत्रेय उवाच इति सन्दिश्य भगवान् बार्हिष्यदैरभिपूजितः पश्यतां राजपुत्राणां तत्रैवार्धर्ददेहरः रुद्रगीतं भगवद स्तोत्रं सर्वे प्रचेतसः जबन्दस्ते तपस्ते पूर्वर्षाणामयुधं जले प्राचीनबर्हिषं शक्तः कर्म स्वासक्तमानसं नारदोऽध्यात्मतत्त्वज्ञः कृपालुप्रत्यबोधयत् श्रेयस्त्वं कथमद्राजन् कर्माणात्मन ईहसे दुःखहानि सुखावाप्तिः श्रेयस्तन्नेह चेष्यते। राजोवाच न जामानि महाभाग परं कर्मापविद्धीः ब्रूहि मे विमलं ज्ञानं येन मुच्येय कर्मभिः गृहेषु कूटधर्मेषु पुत्रदारधनार्दधीः न परं निन्दते मूढो ब्राह्म्यन् संसारवर्मसु। नारद उवाच भो भो प्रजापते राजन् पशून् पश्य त्वयाध्वरे सज्ञापिताञ्चीवः सङ्खान् निर्घृणेन सहस्रशः एते त्वां सम्प्रतीक्षन्ते स्मरन्दो वैशसं तव संवरेदमयः कूढै चिन्तन्त्युत्थितमन्यवः अत्र ते कथयिष्येमुम् इतिहासं पुरातनं पुरञ्जनस्य चरितं निबोधगददो मम आसीत् पुरञ्जनो नाम राजा राजबृहच्छ्रवाकां तस्या विज्ञातमोऽसीत् सखा विज्ञानचेष्टतः सोन्वश्यमाणाचरणं बिभ्राम पृथिवीं प्रभुः नानुरूपं यदा विन्द दभूदविमना इव न साधु मेनेता सर्वा भूतले यावती पुरः कामान् कामयमानोऽसौ तस्य तस्योपपत्तये स एकदा हिमवतो दक्षिणेष्वदसानुषु दधर्म नवविद्याभिः पुरं लक्षितलक्षणां प्राकारोपवनाठाल परिवैरकरक्षणोत्तरणैः स्वरर्यौप्याससैशृङ्गैः सङ्कुलां सर्वतो गृहैः नीलस्फटिकवैढूर्यम् उक्तामरगतारुणैः क्लुप्तकर्म्यस्थलीं दीप्तां श्रिया भोगवतीमिव सभाचत्वररथ्याभिरक्रीडा यदतापनैः चैत्यध्वजपदागाभिरुक्तां विद्रुमवेदिभिः पुर्यास्तु बाह्योपवने दिव्यद्रुमलदाकुले न दह्विंहलाकुल कोलाहलज्जलाशये हिमनिर्झरविपृष्मत् कुसुमाकरवायुना चलत्प्रवालविडबन नलिनीतटसम्बदी नानारण्यं मृगव्रातैरनाबाधै मुनिव्रतैः आहूतं मन्यते पान्थो यत्र कोकिलकूचितैः यदृच्छयाग्रदां तत्र ददर्श प्रमदोत्तमां भृत्यैर्बदशिरा यान्ति एकैकशतनायकैः पञ्चशीर्षाखिना गुप्तां प्रतीकारेण सर्वतः अन्वेषमाणां वृषभं प्रौढां कामरूपिणीं सुनासां सुदतीं बालां सुगपापोलां वराननां समविन्यस्तकर्णाभ्यां बिभ्रतीं कुण्डलश्रियं पिशङ्गनीवीं शुश्रोणीं श्यामां कनकमेखलां पद्म्यां क्वण्ड्यां चलतिं नूपुरैर्देवतामिव स्तनौ व्यञ्जितकैशौरो समवृद्धौ निरन्तरौ वस्त्रान्तेन निगूहन्तीं व्रीडया गजगामिनीं तामाकललितं वीरः संव्रीडस्मितशोभनां स्निग्धेनापां पुङ्गेन स्पृष्टप्रेमोत्प्रेद्ब्रुवाः का त्वं कञ्जफला साक्षी कस्याहिह कुतः सदी इमामुपपुरीभीरु किं चिकीर्षसि शंसमे क एतेनुपदायेत एकादश महाबडाः एदावाललना शुभ्रु कोऽयं ते हि पुरःसरः त्वं हि भवान्यस्य दवाग्रमापतिं विनिज्ञति किं मुनिवद्रकोपने त्वं दङ्क्रिकामाप्तसमस्तकामं क्व पद्मकोशपतितः कराग्रात् नासां वरोर्वन्यतमा भुवि स्पृक्
पुरीमिमां वीरवरेण साकम् अर्हस्य लङ्कत्तुमभ्रकर्मणा लोकं परं श्रीरिव यज्ञपुंसां यद्देशमापाङ्गविखिण्डितेन्द्रियं सव्रीडभावस्मितविभ्रवद्ब्रुवां त्वयापसृष्टो भगवान् मनोभवः प्रबाधदेदानुगृहाण शोभने त्वद्वाननं शुभ्रुसुरातलोचनं व्यालम्बिनीलाळनवृन्दसंवृतम् उन्नीय मे दर्शय वल्गुवाजगम् यद्व्रीडया नाभिमुखं शुचिस्मिते नारद उवाच इदं पुरञ्जनं नारी याजमानमधीरबल् अभ्यनन्दन तं वीरम् असन्धिवीरमोहिता न विदाम वयं सम्यर्तर्तारं पुरुषर्षभा आत्मनश्च परस्यापि गोत्रं नाम च यत्कृतं विधाद्य सन्दमात्मानं विदामन ततः परं येनेयं निर्मिता वीर पुरी शरणमात्मनः एते सखाय सख्यो मे नरा नार्यश्च मानद सुप्ताया मयि जागर्ति नागोऽयं पालयन् पुरीं दिष्ट्यागदोऽसि भद्रं ते ग्राम्यान् कामानभीप्ससे उद्वहिष्यामि तां स्तेहं स्वबन्धुभिररिन्दमाम् इमां त्वमधिष्ठस्व पुरीं नवमुखीं विभो मयोपनीतान् गृह्णानः कामभोगान् शतं समाकां कं नु त्वदनन्यं रमये हर्ह्यरतीत्यमगो विधिम् सबन्धरायाभिमुखशमं शश्वस्तनिर्विदं पशुं धर्मो ह्यत्रार्थकामौ च प्रजानन्दो मृदं यशः लोकाविशोका विरजा यान्न केवलिनो विदुः पितृदेवर्षिमर्त्यानां भूतानामात्मनश्च क्षेम्यं वन्दति शरणं भवेस्मिन् यल्गृहाश्रमः का नाम वीरविख्यातं वदान्यं प्रियदर्शनं न व्रणीत प्रियं प्राप्तं मादृशी त्वादृशं पतिं कस्यामनस्ते भुवि भोगि भोगयोः स्त्रिया नः सज्जेल्भुजयोर्महाभुजः यो नार्थवर्गादिमलं कृणोदद स्मितावलोकेन चरत्यपोहितुं नारद उवाच इति द्वौ दम्पतीं तत्र समुद्यः समयं निदः तां प्रविश्य पुरीं राजन् उमुदाते शतं समाका उपगीयमानो ललितं तत्र तत्र च गायकैः क्रीडन् परिवृतस्त्रीभिर्हृदि नीमाविश्यचुषौः सप्तोपरि कृता द्वारका पुरस्त्यातो द्वे अधः पृथग्विषयगत्यर्थं तस्यां यः कश्चनेश्वरः पञ्चद्वारस्तु पौरस्त्या दक्षिणैगा तदोत्तरा पश्चिमे द्वे अमूषां ते नामानि नृपवर्णये खद्योता वर्विर्मुखी च प्राग्द्वारा वैकत्र निर्मिते विभ्राजितं जनपदं यादिताभ्यां द्युमुत्सवखः नलिनी नालिनी च प्रग्वाद्वारा वेकत्र निर्मिते अवधूतः सखस्त्याभ्यां विषयं यादि सौरभं मुख्या नाम पुरस्तात् द्वास्तयापणबहूदनौ विषयौ यादि पुरन्द्रान्द्र सञ्जविपणान्वितः पितृकृन्नान्द्रबपुर्या द्वादक्षिणेन पुरञ्जनः राष्ट्रं दक्षिण पञ्चालं यादिश्रुतधरान्वितः देवकुर्नाम पुर्याद्वाम् उत्तरेण पुरञ्जनः राष्ट्रमुत्तर पञ्चालं यादिश्रुत्रधरान्वितः आसुरी नाम पश्चाद्वात् तया यादि पुरञ्जनः ग्रामगं नाम विषयं दुर्मदेन समन्वितः निर्वृतिर्नाम पश्चाद्वास् स तया यादिपुरञ्जनः वैशसं नाम विषयं लुब्धकेन समन्वितः अन्धावंश्मीशां पौराणां निर्वापेशस्कृता विभो अक्षणत्वामधिपति ताभ्यां यादिकरोति च स यह्यन्दः पुरगदो विशूचीन समन्वितः मोहं प्रसादं हर्षं वा यादिजायात्मजोद्भवम् एवं कर्मसु संसक्तः कामात्मा वञ्चितो बुधः महिषी यद्यदीहेद तत्तदेवान्वर्तद क्वचित् पिबन्द्यां पिबति मन्दिरां मदविह्वलः अश्नन्द्यां क्वचिदश्नादि जक्षत्यां जसः इक्षिति क्वचित् गायति गायन्द्यां रुदत्यां रुदति क्वचित् क्वचिद्धः सन्ध्यां हसति जल्पन्द्यामनुजल्पति
क्वचिद्धावति धावन्त्यां तिष्ठन्त्यामनुतिष्ठति अनुशेते शयानायाम् अन्वास्ते क्वचिदासदीं क्वचित् शृण्वोति शृण्वन्तां पश्यन्त्यामनुपश्यति क्वचित् शिक्रति जिघ्रन्त्यां स्पृशन्त्यां स्पृशति क्वचिच्चोचतीं जायाम् अनुशोचति दीनवत् अनुहृष्यन्ति हृष्यन्तां मुदितामनुमोदते विप्रलब्धो महिष्यैवं सर्वप्रकृतिवञ्चितः नेच्छन्नु करोत्यन्त्यः क्लैबात् क्रीडामृगो यथा इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे पुरञ्जनोपाख्याने पञ्चविंशतितमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।